ॐ बन्धोककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिर्वाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टोष्टपुटा क्रुद्धा हन्तुं देवीमुपाययोः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतिभोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तान् चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रोघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी शूरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भोत्थ शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैः अपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् सरथस्तस्तथात्युच्चैः गृहीत परमायुधैः भुजैरष्टाभिरतुलैः
व्याप्याशेषं बभो नभः तमायां तं समालोक्य देवी शङ्खमवादयत् जाशब्दं चापि धनुषः चकारादेव दुस्सहम् पूरयामास कुकुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवदविधायिना ततः सिंहो महानादैः त्याजिते भमहामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं श्मामताडयत् कराभ्यां तन्निनादेन प्राक्ष्वनास्ते तिरोहिताः अट्टाट्टः समशिवं शिवदूते चकार तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मंस्तिष्ठतिष्ठेते व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिः मुक्ता ज्वालातिभीषणा आयान्ति मग्निकोटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्तान् चरान् देवी शुम्भस्तत्प्रहितान् चरान् चिच्छेदस्वशरैरुग्रैः शतशोत्थसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघान्तमा सतदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भसम्प्राप्य चेतनामाप्तकार्मुकः आजघान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् आयुतं धनुजेश्वरः चक्रायुधेन दितिजः छादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृतः तस्यापतत एवाशो गदां चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भममरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यः तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सावत्पतद्भुवि ततः सिंहश्चखादोग्रं दंष्ट्राशुण्णशिरोधरान् असुरांस्तांस्तथा काली
शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्मासुराः ब्रह्माणि मन्त्रपोतेन तोयेनान्ये निराकृता माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवाकृताः वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम 9मोऽध्यायः।